अमृतत्वमांशुः हरे ननागन्निहितं गुहायां विभ्राजते तज्जतयो विशन्ति विज्ञानसुनिश्चितार्था संन्यासयोग वितयः शुद्धसत्त्वाः ते ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे तत्रं विपापं परमेश्वभूतं यत्कुण्डलेकं पुरमध्यदग्रस्थं तत्रापि दर्गं गगनं विशोकस्तस्मिन् निगदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतलीनस्य यः परः स महेश्वरः हे सदस्याः भवते पादमूले मया समर्पितां इमां सुवर्णमयीं यत्किञ्चित् दक्षिणां यथोक्त दक्षिणामिव ताम्बूलं च स्वीकृत्य विशेषतः सिद्धिङ्गतस्य परमहंसस्य ब्रह्मीभूतस्य परमेर्चितस्य परात्परस्य अस्मद् गुरोः पूज्य श्री स्वामी नित्यानन्दगिरि स्वामिनः प्रथम वर्ष सांवत्सरिक आराधना कर्मांगम तदंग पूजेन श्री महागणपति पूजा श्रीमद भागवत मूलपारायण प्रवचन नाम संकीर्तन चतुर्वेद पारायण कर्मांगम कर्मांगत्वेन अद्य महागणपति पूजा ओम ध्यास्महे नमो सत्य मित्रं देवं हृदयन्नोस्तु अनुराधान विशावर्धयन्तः संजीवे मेरवदस्तवीरा शिवां वरदं विष्णुं समस्त उदित क्षेत्रद्वारा श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं तदैव बलं तदैव लक्ष्मीव देवे इन्द्रियकं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ महागणपति पूजां करिष्ये आदौ महागणपति पूजां करिष्ये ओम गणानान्वा गणपतिगुं हवामहे कविं ओम ऊर्ध्वस्वरम् अस्मिन् हरिद्राबिम्बे सुमुखं महागणपतिं ध्यायामि महागणपतिम् आवाहयामि महागणपतये नमः रत्नमय सिंहासनार्थम् अक्षतान् समर्पयामि महागणपतये नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि महागणपतये नमः मुखे आचमनीयं समर्पयामि मधुवर्गं कल्पयामि भूर्भुवस्वः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरम् आचमनीयं समर्पयामि महागणपतये नमः वस्त्रार्थम् अक्षतान् समर्पयामि महागणपतये नमः यज्ञोपवीत आभरणार्थे पुष्पाक्षतान् समर्पयामि महागणपतये नमः अलङ्करणार्थे दिव्यपरिमल गन्धान् धारयामि गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि शोभन अक्षतान् समर्पयामि महागणपतये नमः पुष्पमालिकां समर्पयामि पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वकाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम श्री महागणपतये नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि ओम दशांगं महागणपतये नमः
धूपमाग्रापयामि धूपानन्तरम् आचमनीयं समर्पयामि धन्यवरतिं मम परिपालय महागणपतये नमः साक्षात् प्रत्यक्षदीपं सन्दर्शयामि दीपानन्तरम् आचमनीयं समर्पयामि प्राणाय स्वाहा अपानाय स्वाहा प्राणाय स्वाहा महागणपतये नमः कदलीफले निवेदयामि अमृताभिधानमसि निवेदनानन्तरम् आचमनीयं समर्पयामि भूर्भुवस्सुवः पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् ताम्बूलं समर्पयामि समस्तोपचारान् समर्पयामि ओम नमो व्रातपतये अपराध क्षमापणार्थं सर्वमंगल प्राप्त्यर्थं आनंद कर्पूर नीराजनं संदर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि रक्ष रक्षान् धारयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पुष्पमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति महागणपतये नमः वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि छत्रचामरादि समस्त राजोपचारान् समर्पयामि वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वे कार्येषु सर्वदा विघ्नेश्वर महाभाग सर्वलोक नमस्कृता मया आरब्धम् इदं कर्म निर्विघ्नं कुरु सर्वदा सुमुखश्च एकदन्तश्च कपिलः गजकर्णकः लम्बोदरश्च विकटः विघ्नराजः विनायकः धूमकेतुः गणाध्यक्षः बालचन्द्रः गजाननः वक्रतुण्डः शूर्पकर्णः हेरम्बः स्कन्द पूर्वजः कलासङ्ख्यानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य विधायते अभीप्सित अर्थसिद्ध्यर्थं पूजितः यस्सुरैः अपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे महागणपतये नमः मनसोऽभीष्ट अनेककोटि प्रार्थन प्रदक्षिण नमस्कारान् समर्पयामि अनया पूजया महागणपतिः सुप्रीतः सुप्रसन्नः वरदो भवतु महागणपतिः प्रीयताम् गर्भे श्वासीनाम् अपौपस्पृश्य गर्भान् धारयमानः गर्भान् धारयमानः शुक्लाम्बरधरं विष्णुं रक्षण கொடுக்குறீங்களா शुक्लाम्बरधरं विष्णुं ओम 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 उमोपात्त समस्त दुरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थं यशिवः नाम रूपाभ्यां या देवी सर्वमंगल तयोः संस्मरणात् पुंसां सर्वतः जयमंगलं वागर्थाविव संवृत्तौ वागर्थ प्रतिवर्धये जगतः पितरौ वन्दे पार्वती परमेश्वरौ शुभाभ्यां शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैव
वैवस्वत मन्वन्तरे अष्टाविंशति तमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्तिश्री क्रोधिनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे सौरमानेन मेषमासे कृष्णपक्षे अद्य प्रथमायां तदुपरि द्वितीयायां शुभदितौ वासरः वासरस्तु गुरुवासर युक्तायां विशाखा नक्षत्र युक्तायां व्यतीपाद नाम योग कौलव नामकरण शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण प्रतिष्ठायां तस्यां वर्तमानायां द्वितीयायां शुभदितौ श्रीमद् परमहंस परिव्राजक आचार्यवर्य श्री आदिशंकर भगवत पादाचार्यैः स्थापित उत्तराम्नाय ज्योतिर्मठ परंपरायां आगतानां श्रीमद् अखंड परिपूर्ण सच्चिदानंद श्री ज्ञानानंदगिरि गुरुवर्याणां तपोवने ज्ञानानंद निकेतने ज्ञानानंद तपोवने श्री ज्ञानानंदगिरि गुरुवर्याणां गुरुवर्याणां शिष्यवर्गाणां श्री विद्यानंदगिरि स्वामिनः शिष्याणां श्री नित्यानंदगिरि स्वामिनः तपोवने ज्ञानानंद निकेतने वेदांत साधना केंद्रे वेदमात्र प्रसादेन मुमुक्षूणां ज्ञाननिष्ठा सिद्ध्यर्थं सर्वेषां भक्तानां अचंचल निष्कपट हृदभक्ति वैराग्य ज्ञान सिद्ध्यर्थं सर्वलोक हितार्थं च सर्वेषां भक्तमहाजनानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं विशेषतः सिद्धिङ्गतस्य परमहंसस्य ब्रह्मीभूतस्य परमेष्ठितस्य परात्परस्य अस्मत् गुरोः पूज्य श्री स्वामी नित्यानंदगिरि स्वामिनः प्रथम वर्ष सांवत्सरिक आराधन कर्मांगम अद्य महागणपति पूजा स्वः अद्य करिष्यमान भागवत मूलपारायण भागवत प्रवचन नाम संकीर्तन श्वः करिष्यमान चतुर्वेद पारायण एकादश रुद्र पारायण देवी माहात्म्य पारायण महाभिषेक तीर्थनारायण पूजा प्रथम वर्ष आराधन कर्मांगत्वेन अद्य महागणपति पूजाख्यं विशेष अभिषेकं च अद्य करिष्ये। तदंगं कलशपूजां च करिष्ये। महागणपतये नमः। समस्त उपचारान् समर्पयामि। ओम गणानां त्वा गणपतिगुं हवामहे हरिद्राबिम्बात् आवाहितं महागणपतिं यथासुखं यथास्थानं प्रतिष्ठापयामि। शोभनार्थे क्षेमाय पुनरागमनाय च गुंहस्कलो मद्विषिरिन्द्रियाणि अङ्गान्यात्मा विषजालदश्विना आत्मानमङ्गै समधा सरस्वती इन्द्रस्य रूपगुं शतमानमायुः। मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा वेदोदयजुर्वेदः सामवेदोऽप्यथर्वणः अङ्गैर्दैला सर्वे गणजाम्बुकमासिकाः आयान्तु देवभूतार्थं दुरितक्षयकारकाः यमुने देव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पूजाद्रव्याणि प्रोक्ष्य आत्मानं च प्रोक्ष्य
आगमात्वन्तु देवानां सिद्धेश्वर स्वामी नमो नमः। समस्तोपचारान् समर्पयामि। ओम ब्रह्मज्ञानं प्रथमं पुरस्तात् श्रीमदस्वरजो वेन आवः सबुद्ध्यागमास्के विष्ठा सुतश्चयोनिमसदश्चैवः नागे सुपर्णमुपयत्पतन्तकं मृतावेनन्तो अभ्यजक्षतत्वा हिरण्यपक्षं वरुणस्कि दोतन्यमस्योनोषुगणं भुरण्यम् आप्यायस्तु समेदुते विश्वतस्त्वमवृष्टियं भवावाजस्य सङ्गथे यो रुद्रो अग्नयोऽप्स्योषधीशयो रुद्रो विश्वाभवना विवेश तस्मै रुद्राय नमोऽस्तु इदं विष्णुर्विचक्रमे त्रयधानि ददेवतं समूलमस्य पातुं सुरे इन्द्रं विश्वा अविवृतं समुद्रव्यजसङ्गिरः रथीकमगुं रथीनां वाजानागुं सत्पतिं पतिं भूर्भुवस्वः ब्रह्मज्ञानं प्रथमं पुरस्तात् श्रीमदस्वरजो वेन आवः सबुद्ध्यापमास्के विष्ठा सुतश्चयोनिमसदश्चैवः आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपोन्नमापोऽमृतमापः सम्राडापो विराडापस्वराडापश्चन्दागस्यापो ज्योतिगिष्यापो गिजोगिष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापो अपः प्रणयति श्रद्धा वा आपः श्रद्धामेवारभ्य प्रणीय प्रचरति अपः प्रणयति यज्ञो वा आपः यज्ञमेवारभ्य प्रणीय प्रचरति अपः प्रणयति वज्रो वा आपः वज्रमेव भ्रातृव्येभ्य प्रणीय प्रचरति अपः प्रणयति आपो वै रक्षोऽग्निः रक्षसामुपहत्यै अपः प्रणयति आपो वै देवानां प्रियन्धाम देवानामेव प्रियन्धाम प्रणीय प्रचरति अपः प्रणयति आपो वै सर्वा देवताः देवता एवारभ्य प्रणीय प्रचरति अपः प्रणयति आपो वै शान्ताः शान्ताभिरेवासुजसं चमयति देवो वत्सवितो पुनातो अच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः कूर्चाग्रे राक्षसान् घोरान् छिन्दिकर्मविघातिनः त्वामर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मणि वृक्षराजसमुद्बोधा शाखायाः पल्लवत्वचः युष्मान् कुम्भे शर्पयामि सर्वदोषापनुत्तये नारिकेलसमुद्बोधनेत्रहरसम्मत शययादुरिदं सर्वं पापं पीडां च मेनुत सर्वे समुद्रा सरितस्तीर्थानि जनदाकृताः आयान्तु देवपूजार्थं दुरितक्षयकारकाः गङ्गे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। इमं मे वरुणश्रुति हवमध्याचमृडय कामवस्कुराजके तत्त्वायामि ब्रह्मणा वन्तमानस्ताशास्ते अहे नमानो वरुणे हवो दृशगुं समान आयुः प्रमोषीः ॐ भूर्भुवस्वरोम् अस्मिन् कुम्भे सकलतीर्थाधिपतिं वरुणं ध्यायामि वरुणमावाहयामि वरुणस्यैदमासनम् ओम गणानान्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाः शृण्वन्नोतिभिस्सीदसादनं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम ऊर्ध्वस्वरम् अस्मिन् कुम्भे वल्लभामहागणपतिं ध्यायामि महागणपतिम् आवाहयामि महागणपतये नमः इदमासनम् नागराज सुब्रह्मण्य ओम निघर्ष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायानि सहस्रयुग अग्निर्बिभ्राष्टिवसनः वायुश्वेतसिकद्रुकः संवत्सरो विषुवर्णैः नित्यास्ते अनुचरास्तव सुब्रह्मण्योगं सुब्रह्मण्यो इन्द्रागिच्च हरिवा गच्छ मेधातिथेः मेषमस्वस्य मेने गौरावस्कन्दिन्न हल्यायै जार कौशिकब्राह्मण गौतमब्रुवाण तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। ॐ भूर्भुवस्वरोम् अस्मिन् कुम्भे वल्ली देवसेना समेत सुब्रह्मण्यस्वामिनं ध्यायामि सुब्रह्मण्यस्वामिनमावाहयामि सुब्रह्मण्यस्वामिने नमो नमः इदमासनम्।
ओम नमोस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वासूर्यस्य रश्मिषो येषामप्सु तदत्तन्तेभ्यः सर्पेभ्यो नमः या इषवो या दुधानानां ये वा वनस्पतिगमनो ये वा पदेषु जेरते तेभ्यः सर्पेभ्यो नमः ओम भूर्भुवस्सुवरो अस्मिन् कुम्भे नागराजस्वामिनं ध्यायामि नागराजस्वामिनमावाहयामि नागराजस्वामिने नमो नमः इदमासनं सकलाराधनैः स्वर्चितम् अस्य श्री प्राणप्रतिष्ठमहामन्त्रस्य ब्रह्मविष्णुमहेश्वराशयः ऋक्यजुस्सामाथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिस्परा देवता आं बीजं ह्रीं शक्तिः ह्रों कीलकं प्राणप्रतिष्ठापनकाले जपे विनियोगः आम् अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रों मध्यमाभ्यां नमः आम् अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः ह्रों करतलकरपृष्ठाभ्यां नमः आं हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रों शिखायै वषट् आं कवचायुः ह्रीं नेत्रत्रयाय औषध आम् अस्त्रायपत् भूर्भुवस्सुरोमिति दिग्बन्धः ध्यानं रक्ताम्बोधिस्तबोधोल्लसनरोदादिरोदाकराब्जैः पाशं कोदन्तमिक्षोद्भवमलिगुणमभ्यं कुशं मञ्चबानान् दिव्रानास्त्रकपालं त्रिनयननेत्रापीनवक्षोरुहाद्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः परानः आं ह्रीं क्रों क्रों ह्रीं आं यरलवशससहों हंसस्सोऽहं सोऽहं हंसः अस्मिन् कुम्भे अस्यां मूर्तौ प्राणस्तिष्ठतु अस्मिन् कुम्भे अस्यां मूर्तौ जीवस्तिष्ठतु अस्मिन् कुम्भे अस्यां मूर्तौ वाङ्मनश्चक्षुस्तोत्रजिह्वाघ्राणपादवायुस्थानि प्राणापानव्यानोदानसमानाः सप्राणाः सुखं स्थिरं तिष्ठन्तु स्वाहा असूनीते पुनरस्मादुचक्षुः पुनः प्राणमिह नो धेहि भोगं योगपश्येम सूर्यमुच्चरन्तमनुमते हृदयान स्वस्ति आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव वरदो भव प्रसीद प्रसीद स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन अस्मिन् कुम्भेऽस्मिन् सन्निधिं कुरु प्राणप्रतिष्ठापनकाले दाडिमीफलं निवेदयामि ओम सहस्रशीर्ष पुरुषः सहस्राक्षः सहस्रपाद भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्कुलम् आवाहिताभ्यः सर्वाभ्यः देवताभ्यः नमो नमः सपरिवार महागणपतये नमो नमः ध्यायामि पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यं रामृतत्वस्येषानः इदन्येनारोहमि सपरिवार महागणपतये नमो नमः आवाहयामि एतावानस्य महिमा अदोज्जायाविष्टपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि सपरिवार महागणपतये नमो नमः रत्नमय सिंहासनार्थं पुष्पाक्षतान् समर्पयामि त्रिपादोर्भवति पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामद शासनानशने अभि सपरिवार महागणपतये नमो नमः पादयोः पाद्यं समर्पयामि तस्मात् विराजजायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः सपरिवार महागणपतये नमो नमः अस्तयोः अर्घ्यं समर्पयामि यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मैद्मश्रद्धविः सपरिवार महागणपतये नमो नमः मुखे आचमनीयं समर्पयामि सप्तास्यासन् परिधयः सप्तसमितकृताः देवाय यज्ञं तन्वानाः बह्नन् पुरुषं पशुं सपरिवार महागणपतये नमो नमः मधुपर्कं कल्पयामि भूर्भुवस्सुवः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरम् आचमनीयं समर्पयामि तैयज्ञं बहिः प्रोक्षन् पुरुषं च समकृतः तेन देवाय दन्द साध्यार्षयश्चये सपरिवार महागणपतये नमो नमः वस्त्रार्थं पुष्पाणि समर्पयामि तस्मात् यज्ञात् सर्वभूतः
संप्रदं वृषदाज्यं पशोगस्तागिश्चक्रेवायव्यान् आरण्यान् ग्राम्याश्चये सपरिवार महागणपतये नमो नमः यज्ञोपवीत आभरणार्थे अक्षतान् समर्पयामि तस्मात् यज्ञात् सर्वभूतः सामान्य जग्निरे चन्दागुंस जग्निरे तस्मात् यदुस्तस्मात् सपरिवार महागणपतये नमो नमः अलङ्करणार्थे दिव्यपरिमल गन्धान् धारयामि गन्धानामुपरि हरिद्राकुङ्कुमं समर्पयामि अक्षतान् समर्पयामि तस्मादश्वारायन्त एकेजो भयादतः गावो हरिद्रे तस्मात् जाता अजाभयः परिवार महागणपतये नमो नमः पुष्पमालां समर्पयामि पुष्पैः पूजयामि ओम वरुणाय नमः ओम तेजसे नमः ओम स्वरूपिणे नमः ओम अपांपतये नमः ओम मकरवाहनाय नमः ओम जलनिधये नमः ओम तीर्थराजाय नमः ओम पाशहस्ताय नमः ओम अनर्गमणिभूषणाय नमः ओम श्वेतच्छत्रध्वजाय नमः ओम वागिनिरुदतिमध्यस्थाय नमः ओम ज्योतिषांपतये नमः ओम द्वादशांपतये नमः ओम पर्जन्यदेवी समेत वरुणमूर्तये नमो नमः ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम पालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम श्री वल्लभा महागणपतये नमः ओम देवसुताय नमः ओम सर्वस्के देवस्के सुताय नमः ओम ईशानस्के देवस्के सुताय नमः ओम पशुपते देवस्के सुताय नमः ओम उग्रस्के देवस्के सुताय नमः ओम रुद्रस्के देवस्के सुताय नमः भीमस्के देवस्के सुताय नमः ओम महदोर देवस्के सुताय नमः ओम महादेवस्के सुताय नमः ओम स्कंदाय नमः ओम वल्ली देवसेना समेत सुब्रह्मण्य स्वामिने नमो नमः ओम अनंताय नमः ओम तारकाय नमः ओम वासुकये नमः ओम कार्कोटकाय नमः ओम आदिशेषाय नमः ओम महाशेषाय नमः ओम सर्पराजाय नमः ओम सर्पाय नमः ओम शिवरूपिणे नमः ओम नागराजस्वामिने नमो नमः आवाहिताभ्यः सर्वाभ्यः देवताभ्यो नमो नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि नारायण ओम यत्पुरुषं परिवार महागणपतये नमो नमः धूपमाग्रापयामि धूपानन्तरमाचमन्यं समर्पयामि दीप्यस्य जातवेदोपग्नं परिवार महागणपतये नमः साक्षात् प्रत्यक्ष दीपं संदर्शयामि दीपानन्तरम् आचमनीयं समर्पयामि महागणपतये नमः कदलीफले निवेदयामि अमृतापिधानमसि निवेदनानन्तरम् आचमनीयं समर्पयामि भूर्भुवस्सुवः नाभ्या आसीदन्तरिक्षं श्रीष्णोद्यौ समवर्तत तभ्यां भूमिर्दिशश्रोत्र आदे तथा लोकाम् अकल्पयन् पूजीफलसमायुक्तं नागवल्लीतदैकृतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यत महागणपतये नमः कर्पूरताम्बूलं निवेदयामि समस्त उपचारान् समर्पयामि ओम वेदाहमेदं पुरुषं महान्तम् परिवार महागणपतये नमः अपराध क्षमापणार्थं सर्वमंगलप्राप्त्यर्थम् आनन्दकर्पूरनीराजनं सन्दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि लक्षलक्षान् धारयामि
ओम दाता पुरस्तादिमुदाधार चक्रस्थ विद्वान् दुतिशस्त्रः तमेवं विद्वान् मृतैः भवति नान्यः पन्थाय नाय विद्यते योपां पुष्पं वेद पुष्पवान् विदावान् विषमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् विदावान् विषमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति श्रीमार महागणपतये नमः वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि छत्रचामरादि समस्त राजोपचारान् समर्पयामि अनया पूजया भावायुताः सर्वा देवताः सुप्रीताः सुप्रसन्नाः वरदा भवन्तु भद्रं कर्णे विष्णुयाम देवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवबद्धारम् अवधातारम् अवानुजानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निरो नभः त्वं तत्वारि वाक्परिमितापदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः तां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरोम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धं एतत्तव मनुस्वरूपम् तकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारष्टान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सकुंहिता सन्धिः सैषा गणेशविद्या गणगर्षिः विसर्गायत्री छन्दः ॐ श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाणमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तपातदं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं योगी योगिनां परः नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते सुसम्बोधनाय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्वशीर्षं योधीते सब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्वसुखमेधते प्रपञ्चमहापापात्मुच्यते सायमधीयानो दिवसकृतं पापं नाशयति रात्रधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमदर्वशीर्षमशिष्याय न देयं यो यदि मोहादास्यति सपापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमेन साधयेत् अनेन गणपतिमपि शिञ्जति सवाग्नि भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति विद्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न विपेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो राजैर्यजति
भवति श्रेयशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यदति अवाञ्छितफलमवाप्नोति यस्साद्यनुमिद्धिर्यदति सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ पादत्वा सिद्धमन्त्रो भवति महाविघ्नात्मुच्यते महादोषात्मुच्यते महापापात्मुच्यते महाप्रत्यवायात्मुच्यते सर्वविद्भवति एवं वेद इत्युपनिषत् भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्विदत्राः स्थिरैरङ्गैः तुष्टवामुदस्तनोभिः वृद्धश्रवाः स्थिरः पूषा विश्ववेदाः स्थिरस्तार्षो स्वस्तिनो बृहस्पतिर्दधातु ॐ शान्तिः ओम पंचमे मयस्तमे त्रिगंतमे कामष्टमे सोमनष्टमे भद्रंतमे श्रेयस्तमे वस्कष्टमे यशस्तमे पकष्टमे त्रिविनंतमे यंतातमे धत्तातमे क्षेमस्तमे दिदिष्टमे विष्णुन्तमे मनस्तमे संवित्तमे ज्ञात्रंतमे सूष्टमे प्रसूष्टमे धीरंतमे मयस्तमे मदंतमे यक्ष्मन्तमे नामयस्तमे दीवाविष्टमे दीर्घायुष्मन्तमे नमित्रंतमे भयंतमे सुगंतमे शयनंतमे कुशातमे सुदिनंतमे ओम शांति भगवते रुद्राय नमस्ते रुद्रमन्यवो विष्णवे नमः नमस्ते रसुधन्वने बाहुभ्यामुदते नमः यादृश शिवतमा शिवं महोवने धनुः शिवाजरव्यायातवदयानो रुद्रमणय याते रुद्रश्वासनो रघोरावापकाशिनी ज्ञानत्वनुभाषितमया गिरिजन्ता पिताभिषीः शिवाङ्गिरित्रताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वदधात्वा गिरिशाच्छापदामसि यथा न सर्वमिज्जगत यक्ष्वगुं सुमना असत् अध्यबोधति वक्ता प्रमोदीभ्यो विशते अहीकृष्णसर्वाहर्यं भयं सर्वानाशिकालभान्यः असो यत्कांसो अरुणतो प्रस्तुमङ्गलः एते मागुंरुद्रा अभितो दिक्षुश्रुता सहर्षो वीता मुखेन ईमहे असह्यो बृहस्पति नीलग्रीवो विरोधितः अथो ये सर्वानो हन्तेभ्यो नमः प्रमुञ्च धन्मनस्तुभ्यो रात्रियोर्जां राजते हस्तेशवपराधा भगवामपा अवदन्तु समस्वं सहस्राक्षते कृते निश्चेर्यजाना मुखाजिकोनसुमना भव विद्यन्तु रङ्गवर्तिनो विचर्यो बाणवागुमुत अनेकन्नस्केशवहावृस्य दिशङ्गतिः राजेः निर्मेषुष्टमहस्ते बभूवते धनुः नमस्ते स्वायुधायानार्गाय विष्णवे बाभ्यामुदते नमो बाहुभ्यां नमः नमने हरिते तन्मनो हेतिरस्मान् नक्तु विश्वसः अतो यदिक्षिस्तवारे अस्मन्निदेहितं सम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सुस्पिञ्जराय सुषीमते पथीनां पतये नमो नमो वृषाय व्याधिनेन्द्राणां पतये नमो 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 भवस्य हेते जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सुखाय हञ्जाय वनानां पतये नमो नमो स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वायुजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये उच्चैर्घोषाय चुण्डये देवतीनां पतये नमो नमः कृत्स्नवीताविधावते सत्त्वनां पतये नमः व्याधिनीनां पतये नमो नमः कुकुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने विद्मते सत्कराणां पतये वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निजे परिधराय ज्ञानां पतये नमो नमः सत्काभ्यो जिगागुं सद्यो मुष्टनां पतये नमो नमो शिवभ्यो नक्षत्रज्ञः प्रगन्धानां पतये नमो नमो उष्णीशिने गिरिजराय कुरुञ्जानां पतये नमो नमः विष्णुभ्यो धन्वाभ्यष्टवो नमो नमः धन्वाणेभ्यः प्रतिदानेभ्यष्टवो नमो नमः आद्यष्टवो नमो नमो आदीनेभ्यश्चयानेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रद्यष्टवो नमो नमः तिष्ठो लाभद्यष्टवो नमो नमः सभाभ्यः सभापतिभ्यष्टवो नमो नमो अश्वेभ्यो अश्वपतिभ्यष्टवो नमः
वाहिनीभ्यो विज्ञानीभ्यष्टमो नमो नमो गणनाभ्यस्तुकुम्भीभ्यष्टमो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यष्टमो नमो नमो प्रातपतिभ्यष्टमो नमो नमो गणेभ्यो गणपतिभ्यष्टमो नमो नमो विरूपेभ्यो विरूपेभ्यष्टमो नमो नमो महद्भ्यः क्षुल्लकेभ्यष्टमो नमो नमो रथिभ्यो रथेभ्यष्टमो नमो नमो रथेभ्यो रथपतिभ्यष्टमो नमो नमो सेनाभ्यष्टमो नमो नमो शस्त्रभ्यष्टमो नमो सक्षभ्यो रथकारेभ्यष्टमो नमो नमः कुलालेभ्यः नमो नमः पुञ्जिष्टेभ्यो नकारेभ्यष्टमो नमो नमः तन्मनिभ्यष्टमो नमो मृगमुनिभ्यष्टमो नमस्ते जप्युक्तकेशाय साक्षाय तदन्ने नमो दीर्घाय शेषुमते नमो विकस्वाय वामनाय नमो कृतयाय वेद्याय नमः पागुन्द्याय दस्याय वैश्याय हरिद्याय नमो लोभ्याय चोलभ्याय नमो ऊर्ज्याय सूर्याय नमः पर्णाय नमो भगवानाय किरतेज प्रक्षिरतेज नमो वर्किरिकेभ्यो देवानामृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो आनिरहतेभ्यो नमः मीवत्केभ्यः द्रापे अन्तसत्पते दरिद्रनीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्माणोमो येषां विच्छिन्ननाममद याते रुद्रशिवातनो शिवा विश्वाहभेषिणि शिवा रुद्रस्य भेषिणि गीतयानो वृणजीवते इमां रुद्राय तपसे वर्तिने श्रीराज प्रहरामहे मतिं यथा नष्टमदद्विपदे चतुष्पदे पुष्टं पुष्टं ग्रामे अस्मिन् धनातुरं प्राणो रुद्रो मे वीराय नमसा विधेमते यष्टं जयोष्टमनुरागे पितादनश्यामरुद्रप्रणीतो मानो महान्तं कमानो भगवानो क्षन्तं कमानो मानो मदीपितरमोदमातरं प्रियामानस्तरुवो रुद्ररीषः मानस्तो वेदनये मान आयुष्मानो घोषमानो अश्वेशरीरिषः वीरान्मानो रुद्रभाविजोपदीरविष्मन्तो नमसा विधेमते आराधे गोभ्रौदपुरुषज्ञे वीराय नमस्ते अन्यन्ते अस्मन्निव बन्धु सेनाः नमस्ते अस्तु भगवः यास्ते सर्वगुं हेतयोऽन्यमस्मन्निव बन्धुराः मीशानो भगवः प्राचीनां मुखायुधे सहस्राणि दर्शोगे रुद्रादिभूम्यां तेषागुं सरसयोजने धन्वानि धर्मसि अस्मिन् महत्यन्नवे अन्तरिक्षे भवाहि नीलग्रीवादिघण्टाः सर्वा क्षमाचराः नीलग्रीवादिघण्टाः भगुं रुद्रापश्रुताः नीलग्रीवाविलोकिताः ये भूतानामधिपतयो विशिखासर्पवर्तिनः अनिष्टमे दीक्षातमे पुष्टमे ऋतुष्टमे ऋतुष्टमे होरात्रयो दृष्ट्या बृहद्रसन्तरे मे यज्ञेन कल्पेताम् कल्पाष्टमे पञ्चाष्टमे त्रिविष्टमे त्रिवीष्टमे दिव्यवाष्टमे दिव्योहीतमे पञ्चाविष्टमे पञ्चावीष्टमे त्रिवत्सष्टमे त्रिवत्साष्टमे दिव्यवाष्टमे दिव्योहीतमे पृष्ठवाष्टमे शातमे वशादमुनषपष्टमे बेहत्तमे नद्वान्तमे धेनुष्टमायुर्यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् विश्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादशमे तिस्रष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे नवदशतमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकविंशतिष्टमे त्रयस्त्रिंशतिष्टमे चतुष्टमे अष्टोत्तमे द्वादशतमे षोडशतमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वादशविंशतिष्टमे चतुर्विंशतिष्टमे चत्वारिंशतिष्टमे चतुश्चत्वारिंशतिष्टमे अष्टाचत्वारिंशतिष्टमे द्वादशसप्तदश
सर्वाणि रूपाणि विजित्य धीरा नामानि कृत्वाभिमतनिगदास्ते पुरस्ताद्यमुदाधार तमेवं विद्वान् हृदयगौरी धान्यपन्थायनाय देहनागं महिमानसगन्धे पूर्वे साध्या सन्ति देवाः विश्वकर्मणसमवर्तानि तस्य देवागतद्रोपमेति तत्पुरुषस्य विश्वमादानमते देवाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं भवति नान्यपन्था विद्येयनाय प्रजापतिर्थे अन्तः कदायमानो भूता विदायते स्थितिरा प्रजानन्द्योनिम् परीचीनां पदनिसन्धिवेधः यो देवेभ्यः आदपरि यो देवानां विदः पूर्वो यो देवेभ्यो जातः नमोऽस्ताय ब्राह्मणे ब्राह्मणं जनयन्तः देवार्गे तद्ब्रवन् यस्त्वैवं ब्राह्मणोऽस्यात् तस्य देवा सन्नसे क्रीशते लक्ष्मी च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपं अश्विनो व्याप्तं विश्वं मनिषाणां मनिषाणां सर्वं मनिषाणां सहस्रशीर्षं देवं विश्वाक्षं विष्णुभुवं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वजीवती पतिं विश्वस्यात्मेश्वरं शाश्वतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मणत्वं नारायणः परः नारायणपरो ध्याता ज्ञानं नारायणः परः यस्य किञ्चित् सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्थितः पद्मकोशप्रतीकाटकं हृदयं च विधोमुखम् अधो निश्चापितस्यान्ते गुणाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं सर्वदगुं शिलाभिस्कुलं पत्याकोशसन्निभं दस्यान्ते सुशिलगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये विश्वाद्यर्विश्वतोमुखः स्वोग्रभक्तिवनतिष्ठन्नाहारमचरकविनी दुर्यभूर्णोदश्रायी रश्मयस्तस्य दन्तदाः तस्य मध्ये वन्यशिखानीयो ओत्थामिवस्थितः नीततो यतवज्जस्ताच्युल्लेखे बभास्वरा पीताभास्वज्जमोपमा तस्याः मध्ये व्यवस्थितः सप्तम् हृदयवस्तः निस्सेन्द्रप्तोऽक्षरः परमस्वराट् सत्यं विष्णोर्नकं वीर्याणि कृष्णमसि विष्णो अन्यपदेस्तो विष्णो क्यूतसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तस्य प्रियमपि पाथोष्य सरोगित्वदेव युगो वदन्ति गुरुक्रमस्य सैवन्दुरिक्था विष्णोः पदे परमे मद्बहुत्सः वदद्विष्णुस्तपदे वीर्याय मृगोनभीमप्तजरो गिरिष्टाः यस्योरुषुतृषविक्रमणेषु अधिक्षियन्ति भुवनानि विश्वाः परो मात्रया ध्रुवारुधान् तते महित्वमन्वष्टिमन्ति भेदे विद्मरजसी पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवी मेष एतां क्षेत्राय विष्णुत्वशेषस्यन् सुवासोऽस्य कीरयोजना सह वृक्षदिगं जनिमाचकार देव पृथिवी
एष एतां चक्रमे तत्तु सम्महित्वा प्रविष्णुरस्तु तपसस्तवीयान् वेषगिह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेषान्यदेवतं नमोनमस्य वाकुन्दुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत् यतो व्रतानि तत्पशे इन्द्रस्यसखा तद्विष्णोः परमम् अतमं सदा पश्यन्ति सूरयः दिवीवचक्षुरादं दत्तिप्रासोऽधिपन्यम् ॐ यशृन्दतां शभो विश्वरूपः छन्दोभ्योऽतिमृताः सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विदर्शनं हित्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्वमम् कोशोऽधि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति विदन्वाना कुर्बाना क्षीरमात्मनः पादागं शिवमगावश्च अन्नपाने च सर्वदा सुतो मे श्रियमावः गोमशां वशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा इमायन्तु ब्रह्मचारिणः स्वाहा नमायन्तु ब्रह्मचारिणः स्वाहा क्षमायन्तु ब्रह्मचारिणः स्वाहा तमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयान्वस्य सोसानि स्वाहा तन्वाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे दिवगहन्वयिमृते स्वाहा यथा प्रवतायन्ति अहर्जनम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा पतिवेशोऽधि प्रमापाहि क्रमावज्यस्व मेधा देवी जुषमाना नभागा विश्वाजी भद्रासु मनस्यमाना त्वया जुष्टा उदमाना नृत्तान् बृहत्पदेम विदधे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते स्वसुदानो जुषस्वत्र विनो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उभावादत्तां पुष्करस्वजा अप्सराजुदया मेधा गन्धर्वेषु जन्मनः दैवीं मेधा सरस्वती सामां मेधा सर्गर्जुषका स्वाहा मेधा सर्वविश्वरूपा हिरण्यवर्णा जगती जगम्य ऊर्जस्वती पयसा बिम्बमाना सामां मेधा सुकृतिकाशन्ता मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधा मयि प्रजा मयि इन्द्रेन्द्रियं ददातु मयि मेधा मयि प्रजा मयि प्राचोदितातु हंसाय विद्महे ब्रह्महंसाय धीमहि तन्नो हंसः प्रचोदयात् प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातरमिन्द्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातस्वाममुदरुद्रगं भवेम प्रातर्जितं भगमुग्रगं भवेम वयं पुत्रमदितेभ्यो विधर्ता आर्द्रश्चित्यं मन्यमानसन्दश्चित् राजादित्यं भगं बक्षीत्याः भगप्रणेतर्भगसत्यराजः भगेमान्त्रियमगकण्डबन्धमन्तस्याम उदेतानीं भगवन्तस्याम उदप्रविद्वौतमध्ये अह्नामुदोदितामघवन् सूर्यस्य वयं देवानाकुं सुमतौ स्याम भगेव भगवागुमस्तु देवाः तेन वयं भगवन्तस्याम तन्वाभगसरसैज्यो हवीमि तनो भुगपुर एता भवेः समर्थरायोषधो नमन्त रथिक्रावे वसुदये पदाय अर्वाचीनं वसुविनं भगन्नः रथमिवाश्वावाजिनः आवहन्तो अश्वावतीर्गोमतीर्नौषासः वीरवती सदमुच्छन्तु भद्राः कृतन्दुहाना विश्वतः प्रपीनाः यूयं वात स्वस्तिभिस्सुदानः व्योमाग्ने भागिनकुं दन्तमथा भागिं जिगीर्षति भागमग्नेकं कुरु मामग्ने भागिनं कुरु स्वाहा भाग्यदेवतायै नमः आवातवाहि भेषजं विवातवाहि यत्रपः त्वगुं हि विश्वभेषजो देवानाः वायुं प्रपद्येनार्तान् देवतां प्रपद्ये स्वस्ति मानसानि प्राणापानो मुच्योर्मापादं प्राणापानो मामाहासिष्ठम्
मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां योऽभ्यानोद्धातो जुभिरक्तभिः परिपातमस्मान् जिष्टे दृश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदिदुस्सिन्धु सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहैः ॐ शान्तिः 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 नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परागुर्माहमर्षीन् मन्त्रकृतो मन्त्रपतीं परादां वैश्वदेवीं वाचमुद्यासगुं शिवामतस्तां जुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगते शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो शुश्रूषेण्या मनुष्ये एभ्यस्तं मा देवा अवन्तुषो भागै पितरो नुमदन्तु ॐ शान्तिः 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 तच्छङ्गोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो स्वद्विपते रञ्जतुष्पते ॐ शान्तिः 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 आवाहिताभ्यः सर्वाभ्यः देवताभ्यो नमो नमः समस्तोपचारान् समर्पयामि ॐ सोमो वा एतस्य राज्यमादत्ते यज्ञेन यज्ञमयजन्ददेवाः तानि धर्माणि प्रथमान्यासन् ते हनागमनिमानसन्ते पूर्वे ताभ्यां सन्ति देवाः आवाहिताभ्य सर्वाभ्यो देवताभ्यो नमो नमः सपरिवार महागणपतये नमो नमः समस्तोपचारान् समर्पयामि शोभनार्थे क्षेमाय पुनरागमनाय च ॐ देवस्कृत्वा सवितुः प्रसवे तदस्मै देवाराधन्तामृतज्ञदेवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टं च वीतं च उभेदनो द्यावा पृथिवी अकुम्भतस्पादाम् इह गतिर्वामस्केदं च
नमो देवेभ्यः तमेव भान्ति ओम विनायकाय ओम विनायकाय नमः ओम विघ्नराजाय नमः ओम गौरीपुत्राय नमः ओम गणेश्वराय नमः ओम स्कंदाधृताय नमः ओम अव्ययाय नमः ओम भूताय नमः ओम दक्षाय नमः ओम अध्यक्षाय नमः ओम द्विजप्रियाय नमः ओम अग्निगर्भश्चिदे नमः ओम इंद्रश्रीप्रदाय नमः ओम वाणीफलप्रदाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम सर्वतनयाय नमः ओम सर्वरीप्रियाय नमः ओम सर्वात्मकाय नमः ओम सृष्टिकर्त्रे नमः ओम देवानीकार्चिताय नमः ओम शिवाय नमः ओम शुद्धाय नमः ओम मुद्रिप्रियाय नमः ओम शांताय नमः ओम ब्रह्मचारिणे नमः ओम गजाननाय नमः ओम वैमात्रेयाय नमः ओम मुनिस्तुत्याय नमः ओम भक्तविघ्नविनाशकाय नमः ओम एकदन्ताय नमः ओम चतुर्बाहवे नमः ओम शक्तिसंयुताय नमः ओम चतुर्बाहवे नमः ओम लंबोदराय नमः ओम शूर्पकर्णाय नमः ओम हरये नमः ओम ब्रह्मविदुत्तमाय नमः